पुण्डरीकाक्ष नमस्ते पुरुषोत्तम नमस्ते सर्वलोकात्मन् नमस्ते तिग्मचक्रिणे नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः ब्रह्मत्वे सृजते विश्वम् स्थितौ पालयते नमः रुद्ररूपाय कल्पान्ते नमस्तुभ्यं त्रिमूर्तये देवायक्षासुरा सिद्धा नागा गन्धर्व किन्नरा पिशाचाराक्षसाश्चैव मनुष्या पशवश्च ये पक्षिणस्थावराश्चैव पिपीलिकसरीसृपा भूम्यापो निर्नभो वायु शब्दस्पर्शस्तथा रसः रूपं गन्धो मनो बुद्धिः आत्मा कालस्तथा गुणा एतेषां परमार्थश्च सर्वमेतत्त्वमच्युत विद्या विद्ये भवान् सत्यम् असत्यं च विषामृत प्रवृत्तं च निवृत्तं च कर्म वेदोदितं भवान् समस्त कर्म भोक्ता च कर्मोपकरणानि च त्वमेव विष्णो सर्वाणि सर्वकर्मफलं च यत् मय्यन्यत्र तथा शेष भूतेषु भुवनेषु च तवैव व्याप्तिरैश्वर्य गुणसंसूचिका प्रभो त्वां योगिनश्चिन्तयन्ति त्वां यजन्ते च यज्विन हव्यकव्यभुगेकस्त्वं पितृदेवस्वरूपदृक् सर्वभूतेषु सर्वात्मन् या शक्तिरपरा तव गुणाश्रया नमस्तस्यै शाश्वतायै सुरेश्वर यातीतगोचरा वाचां मनसां च विशेषणा ज्ञानिज्ञानपरिच्छेद्या तां वन्दे शेश्वरीं पराम् ॐ नमो वासुदेवाय तस्मै भगवते सदा व्यतिरिक्तं न यस्यास्ति व्यतिरिक्तोऽखिलस्य यः नमस्तस्मै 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 महात्मने नामरूपं न यस्यैको योऽस्तित्वेनोपलभ्यते यस्यावताररूपाणि समर्चन्ति दिवौकसः अपश्यन्तः परं रूपं नमस्तस्मै परात्मने योऽन्तस्तिष्ठत्यशेषस्य पश्यतीशुभाशुभम् तं सर्वसाक्षिणं विष्णुं नमस्ते परमेश्वरम् नमोऽस्तु विष्णव तस्मै यस्याभिन्नमिदं जगत् ध्येयः स जगतामाद्य प्रसीदतु ममाव्ययः यत्रौतमेतत् प्रोतं च विश्वमक्षयमव्ययम् आधारभूत सर्वस्य प्रसीदतु स मे हरिः नमोऽस्तु विष्णवे तुभ्यं नमस्तस्मै पुनः पुनः यत्र सर्वं यतः सर्वं यः सर्वं सर्वसंशयः सर्वगत्वादनन्तस्य स एवाहमवस्थितः मत्त सर्वमहं सर्वं मयि सर्वं सनातने अहमेवाक्षयो नित्य परमात्मात्मसंश्रयः ब्रह्मसंज्ञोऽहमेवाग्रे तथान्ते च परः पुमान्